अस्तु तर्हि गणेशवन्दनां कृत्वा आरम्भं कुर्मः। ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। हाँ, गतदिवसे यत् समाप्तं ततः वयम् अग्रे चलिष्यामः न। कस्यापि स्मरणे अस्ति किं किं पठितवन्तः गतदिवसे? द्वितीया विभक्ति महोदय। तर्हि एकमेकं वाक्यं। जनकः कारयानेन कार्यालयं गच्छति। सम्यक्। अन्यः? शिक्षिकीं पठामि। सम्यक्। अन्यः? अहं फलेन खादामि। खादामि। सम्यक्। खादामि। अहं हस्तेन लिखामि। सम्यक्। अहं नूतनवस्त्रं क्रीणामि। नूतनवस्त्रं क्रीणाति। अस्तु। केन क्रीणाति? धनेन। धनेन नूतनवस्त्रं क्रीणामि। सम्यक्। अस्तु तर्हि अग्रे श्वेताजी आरम्भं करोतु अग्रे। आं महोदय, नमो नमः। अस्तु तावत् अहम् एकवारं बोधयामि। सः अस्ति, सा अस्ति, तत् अस्ति, भवान् अस्ति, भवती अस्ति, अहम् अस्मि। न जानन्ति? पूर्वं मन्ये एकवारं स्मरणे स्यात् न। पुनः सः ददाति, सा ददाति न। पूर्णं वाक्यं वदन्तु। अनन्तरं तत् ददाति। अग्रे अग्रे पुनः अहं ददामि। सम्यक्। अग्रे सा करोति न। पुनः तत् करोति। अग्रे आम् भवती आम् अहं करोमि। सम्यक्। ते सन्ति। यथा कस्यापि बहु ध्वनिः आगच्छति। ते सन्ति। सः अस्ति, ते सन्ति। तथैव वदन्तु। ताः सन्ति। आम्। अग्रे तानि सन्ति। पुनः अग्रे वयं स्मः।
भवन्तः ये आगच्छन्ति भवताम् एकं नवीनम् अहं समूहं निर्मास्यामि तस्मिन् समूहे भवन्तः भवन्तु यतो ये न आगच्छन्ति तेभ्यः किमर्थम् अहं पाठ्यसामग्रीः ददामि न न आगच्छन्ति चेत् आवश्यकता नास्ति तेषाम् पञ्जीकरणं तु कुर्वन्ति अहं चिन्तयामि यत् 50 पर्याप्ताः 25 तु आगमिष्यन्ति एव न्यूनातिन्यूनं किन्तु इदानीं स्थितिः 10 अपि न आगच्छन्ति तर्हि अग्रे किमर्थं महोदय फरवरी वाला प्रमाण पत्र भी नहीं मिला। न इदानीं न आगतमस्ति हाँ ते ददति ताः ददति ताः ददति सम्यक् अग्रे ददति तानि ददति पुनः भवन्तः ददति भवन्तः ददति अग्रे भवत्यः ददति वयं स्मः। वयं दद्मः वयं दद्मः आम् एवमेव अस्ति न अग्रे चलामः यथा तथा यथा शैत्यम् उत्तरभारते भवति तथा दक्षिणभारते न भवति यथा दिल्ली नगरे प्रदूषणं भवति तथा अन्यत्र न भवति यथा माता वदति तथा पुत्री करोति अथवा यथा राजा तथा प्रजा यथा नामो तथा गुणः न एवमेव भवन्तः वाक्यानि वक्तुं शक्नुवन्ति यथा उदाहरणमस्ति यथा तेन्दुलकरः क्रीडति स्म तथा अहं न क्रीडामि अथवा तथा वीरेन्द्रसहवागः न क्रीडति यथा पीटी उषा धावति तथा रमा न धावति यथा भवान वदत् तथा अहं करोमि। वदन्तु अन्येपि गीता महोदय यथा गोपाल महोदय संस्कृतं वदति तथा अहं न वदामि। शिक्षा नायक जी तथा अहं न पचामि। सम्यक विजय दुबे यथा माता वदति तथा अहं न वदामि। राधे राधे भवतः स्वास्थ्यं कथमस्ति महोदय अधुना सम्यक् अस्ति अस्तु महोदय। यथा यथा श्रीकृष्णः भगवद्गीते वदति भगवद्गीतायां भगवद्गीतायां वदति तथा अहं कर्तुम् अवश्यं तथा कर्तुं प्रयत्नं करोमि अवश्यं भवति। अवश्यमपि योजयितुम् अवश्यं प्रयत्नं करिष्यामि न अवश्यं करोमि। शालिनी महोदय अहं महोदय यदा वसन्तकालः तदा कोकिले यथा तथा यथा जैसे वैसे न यदा तदा तु भिन्नं भवति यदा तदा न यदा जब तब यदा अत्र अस्ति यथा तथा यथा तथा यथा तथा यथा तथा यथा तथा। अस्तु वदतु भवती वदतु आरम्भे। यदा वसन्तकालः तदा कोकिले कूजति। न तत्र एतत् उदाहरणमस्ति यदा वसन्तकालः आगच्छति तदा कोकिलाः
कूजति, किन्तु अत्र अस्ति यथा तथा यथा तथा। न, तत्र तत् उदाहरणमस्ति यदा तदा जब तब न, अत्र अस्ति यथा तथा हाँ न, महोदय। जैसे तैसे या जिस प्रकार से उस प्रकार से। यथा माता वदति, जिस प्रकार से या जैसे माता बोलती है, तथा पुत्री करोति, वैसे ही पुत्री करती है। हाँ महोदय। कृष्णकांत महोदय। यदा माता वदति तदा पुत्री करोति। यदा न यथा, यथा ऊपर लिखा हुआ दिख रहा होगा। हाँ, यथा माता माता वदति तथा पुत्री करोति। प्रीति जायसवाल महोदय। यथा माता पचति तथा अहम न पचामि। धापू चौधरी। यथा युवकः चलति तथा वृद्धः न चलति। तथा वृद्धः न चलति। अस्तु, सम्यक्। ऋषिराजः। महोदय, यथा पिता वदति तथा अहम करोमि। पिता न पिता, यथा पिता वदति तथा अहम करोमि। अग्रे अत्र वाक्यानि सन्ति, भवन्तः दृष्ट्वा क्रमशः एकमेकं वाक्यं वक्तुं शक्नुवन्ति न, अथवा नवीनमपि वाक्यं वक्तुं शक्नुवन्ति। भवद्भ्यः उदाहरणरूपेण अत्र सन्ति न। तर्हि गीता सोलंकी महोदय, शीघ्रं शीघ्रं वदन्तु, येन अग्रे चलामि अहम्। यथा यथा लता मंगेशकर महोदया गायति तथा अहम न गायामि। सम्यक्। यथा नर्तकी नृत्यति तथा अन्या न नृत्यति। प्रीति जायसवाल महोदय। यथा राजकुमार अभिनीतवान तथा अन्य न अभिनीत। अन्यः न अभिनीतवान्। सम्यक्। प्रिया भारती महोदय। राधे राधे। यथा सिंहः गर्जति तथापि पिता गर्जति। यथा सिंहः गर्जति तथा पिता अपि गर्जति। अस्तु, तथा पिता अपि गर्जति। ऋषिराजः। यथा कालिदासः काव्यं रचितवान् तथा अहं न रचयामि। तथा अहं न रचयामि। सम्यक्। रोहित कुमारः। शालिनी महोदय। आम् महोदय। यथा भवान् प्राप्तं करोति तथा फलं प्राप्नोति। यथा भवान् करोति तथा फलं प्राप्नोति। अस्तु। न, अत्र भविष्यति यत् यत् भवान् करोति तत् प्राप्नोति न, जो करते हैं वह प्राप्त करते हैं। यहाँ अत्र अस्ति यथा तथा, नाम आंग्ले किं भविष्यति वदतु श्वेते। एकवारं वाक्यं पुनः वदतु। यथा रजकः वस्त्रं क्षालयति तथा अहं न क्षालयामि न, यथा तथा, यथा नाम तथा गुणः। अस्तु। Like he washed the clothes, I don't wash the clothes like him. मतलब एवमेव प्रकारेण। यथा भवान् संस्कृत भाषा वदति तथा अहं न वदामि। संस्कृत भाषां न, अथवा संस्कृत भाषायां। तत्र यथा जैसे तैसे न, जिस प्रकार से उस प्रकार से न। अब एतस्य अपेक्षया सरलं तु अहं न जानामि यत् किमपि भविष्यति। यथा सिंहः गर्जति तथा पिता न गर्जति अथवा पिता न वदति। यथा नरेंद्र मोदी महोदयः भाषणं करोति तथा अन्यः न करोति न।
स्म अग्रे चलतु स्म वदिष्यति अग्रे अथवा अहमेव कारयामि। आवाज आपकी कट रही है महोदय। हरि ओम। अधुना आगच्छति। अस्तु स्म कश्चन बालकः आसीत्। अत्र भविष्यति कश्चन बालकः अस्ति स्म। न आसीत् स्थाने अत्र भवति। अस्तु पश्यन्तु स्म इत्यस्य प्रयोगः भवति भूतकाले न यदा किमपि कार्यं भवति तदनन्तरं यत् अभवत् न यत् समाप्तं नाम भूतकालस्य तत्र वर्तमानकाले यदस्ति या धातुः तत्र स्म इति प्रयोगं कृत्वा सरलरीत्या भूतकालवत् प्रयोगः भवति। यथा आसीत् इति अस्ति भूतकाले न कश्चन बालकः आसीत्। तर्हि अत्र यदि नाम लट् लकारस्य प्रयोगः वर्तमानकालस्य तदनन्तरं स्म इति योजयामः तदा भूतकाले भवति। कथम् इति पश्यामः। तस्य नाम मोहनः। कश्चन बालकः आसीत् तस्य नाम मोहनः। एकदा सः जनकेन सह आपणं गच्छति स्म। अधुना अत्र गच्छति स्म यत्र अस्ति अत्र भवन्तः अगच्छत् अपि कर्तुं शक्नुवन्ति। एकदा सः जनकेन सह आपणम् अगच्छत् अथवा एकदा सः जनकेन सह आपणं गतवान् न यतोहि वतु प्रत्ययस्य अपि प्रयोगः भूतकाले एव। तदनन्तरं लङ्लकारस्य प्रयोगः अपि भूतकाले। किन्तु यदि लट् लकारस्य वर्तमानकाले प्रयोगः भवति तत्र स्म इति योजयामः तदा भूतकालवत् प्रयोगः भवति। अवगतवन्तः सर्वेपि। जब लट् लकार में स्म इसका योजन कर देते हैं, योग कर देते हैं, लगा देते हैं तो वह भूतकाल की तरह प्रयोग होता है उसका न। एकदा सः जनकेन सह आपणं गतवान् अथवा अगच्छत् स्थाने गच्छति स्म न सरलरीत्या। सः चाकलेहम् इच्छति स्म। जनकः चाकलेहं न दापयति स्म। मोहनः रोदनं करोति स्म। जनकः वदति स्म चाकलेहं मा खादतु दन्तेषु कीटाः भवन्ति। किन्तु पुत्रः न शृणोति स्म। तदा जनकः तं ताडयति स्म। पुत्रः रोदनं कुर्वन् गृहं गच्छति स्म। जनकः चाकलेहं न ददाति स्म। सः बालकः अम्बां वदति स्म। तदा अम्बा तं पुत्रं लालयति स्म। अत्र स्म इत्यस्य प्रयोगं दृष्टवन्तः। इतोपि अभ्यासं वयं करिष्यामः न। चिन्तयन्तु भवन्तः रेल स्थानके गतवन्तः न। रेल स्थानकम् इत्युक्ते क्षम्यतां महोदय, आवाज भवतः ऑडियो आवाज नहीं आ रही है तुम्हें। ध्वनिकर्तनं भवति वा मम? ध्वनि न आगच्छति महोदय। अधुना अधुना सम्यक् आगच्छति। मध्ये मध्ये तुटक् भवति महोदय। तु पूर्वं यदासीत् तत् अवगतवन्तः वा न भवन्तः? आं महोदय, आं।
नाम यत्र स्म इत्यस्य प्रयोगः भवति वर्तमानकाले तत्र स्म वर्तमानकालस्य अनन्तरं स्म इति प्रयोगं कुर्मः तदा भूतकालवत् लङ्लकारवत् तस्य प्रयोगः भवति। एकवारं चिन्तयन्तु भवन्तः रेलस्थानकं गतवन्तः तस्मिन् रेलस्थानके भवन्तः किं किं श्रुतवन्तः तत् वदन्तु। ध्वनिः गच्छति सम्यक् मम? आं महोदय। तर्हि यथा भिक्षुकः याचते स्म न, भिक्षुकः याचनं करोति न, तदा भिक्षुकः याचते स्म। कः किं करोति स्म तस्मिन् सन्दर्भे एकम् एकं वाक्यं वदन्तु। रेलस्थानकं तु सर्वेपि गतवन्तः, रेलयात्रां कृतवन्तः वा न? आं महोदय। तर्हि एकम् एकं वाक्यं वदन्तु। धनिकः ददाति स्म। धनिकः ददाति स्म, सम्यक्। अन्यः? भारवाहकः नयति स्म। भारवाहकः नयति स्म, सम्यक्। बहुजनाः गच्छन्ति स्म। बहुजनाः गच्छन्ति स्म, सम्यक्। बहुस्थाने बहवः अपि कर्तुं शक्नोति, बहवः जनाः गच्छन्ति स्म। वदतु महोदय। अहं नृत्यं करोमि स्म। सम्यक्, भवती नृत्यं करोति स्म। अन्यः? वदतु। महिला भाषते स्म। महिला भाषते स्म, अस्तु। सेवकाः सहन्ते स्म। सेवकाः सहन्ते स्म, सम्यक्, शोभनम्। अन्यः? नाम बहुवृक्षान् पश्यति स्म। ऋषिराजः याचते स्म। भिक्षुकः याचते स्म, ऋषिराजः वदिष्यति। भिक्षुकः ददाति स्म। भिक्षुकः ददाति स्म। भिक्षुकः यः अस्ति सः कथं दास्यति? सः तु याचते स्म न। आशीर्वादम्। आशीर्वादम्, अस्तु। नाम इतोपि तु श्रुतवन्तः पिष्टकं कोऽपि ददाति न, कोऽपि गुटकां ददाति, नाम क्रयणं करोति न। किं किं श्रुतवन्तः? केवलम् एतावदेव, अन्यवाक्यानि अपि वक्तुं शक्नुवन्ति न। चलतु, भवतु ज्ञातवन्तः यत् आसीत् चायं ददाति। चायम् इति भवति स्म न। टीका क्रीणाति स्म। इदानीं दिनचर्या विषये वयं पश्यामः। संस्कृतं पठामि स्म। गुरुः ज्ञानं ददाति स्म, सम्यक्। चलतु, अधुना दिनचर्या विषये वयं पठिष्यामः न। कस्य दिनचर्या का? इदानीं पश्यन्तु, मम दिनचर्या आवश्यकं नास्ति यत् मम दिनचर्या एवमेव भवेत्, केवलम् अत्र दर्शनार्थं वाक्यार्थमेव अस्ति। अहं 5वादनतः 6वादनपर्यन्तं वादनपर्यन्तं, ध्यानेन शृण्वन्तु, वादनतः वादनपर्यन्तं। यदि दिनाङ्कः अस्ति चेत् दिनाङ्कतः दिनाङ्कपर्यन्तं, दिनाङ्क इस दिनांक से इस दिनांक तक न, इतने बजे से इतने बजे तक न। 5वादनतः 6वादनपर्यन्तं, वादनतः वादनपर्यन्तं न। अन्यथा बहवः वदन्ति केवलं तः अग्रे तु वदन्ति किन्तु अन्ते न वदन्ति। वादनतः वादनपर्यन्तम्। अहं 5वादनतः 6वादनपर्यन्तं योगासनं करोमि, 6:30 7वादनपर्यन्तं स्नानं करोमि, 7:30 8वादनपर्यन्तं पूजां करोमि, 8वादनतः 9वादनपर्यन्तम् अध्ययनं करोमि, 9वादनतः 10वादनपर्यन्तं गृहकार्यं करोमि, 11वादनतः
पञ्चवादनपर्यन्तं विद्यालयं गच्छामि। सपादपञ्चवादनतः सपादषड्वादनपर्यन्तं क्रीडां करोमि। सार्धषड्वादनतः अष्टवादनपर्यन्तम् अभ्यासं करोमि। 10:00-अष्टवादनतः 9:00-वादनपर्यन्तं भोजनं करोमि। पादोनदशवादनतः 5:00-वादनपर्यन्तं निद्रां करोमि। तर्हि एतावतानि एवमेव वाक्यानि अभवन्। अधुना भवन्तः कदा किं कुर्वन्ति एकम् एकं वाक्यं वदन्तु। ज्ञातवन्तः सर्वेपि? तर्हि ऋषिराजः। अहम् 8:00-वादनतः 9:00-वादनपर्यन्तम् अध्ययनं करोमि। सम्यक्, शोभनं। शिक्षानायक जी। अहम् 8:00-वादनतः 9:00-वादनपर्यन्तं क्रीडामि। बापू चौधरी। अहम् 8:00-वादनतः 9:00-वादनपर्यन्तं संस्कृतं कक्षां करोमि। संस्कृतकक्षां करोमि अथवा संस्कृतस्य कक्षां, न भिन्नं करोति चेत् संस्कृतस्य कक्षां। विजय दुबे जी। भवता ध्वनिः न आगच्छति। किमपि उक्तवान् सम्यक् एव उक्तवान् स्यात् मन्ये। गीता महोदय। अहं 9:00-वादनतः 10:00-वादनपर्यन्तं गृहकार्यं करोमि। सम्यक्। कृष्णकान्त महोदय। अहं 7:00-वादनतः 8:00-वादनपर्यन्तम् अध्ययनं करोमि। राधे राधे बालाजी। अहम् 11:00-वादनतः माध्याह्निके काले 3:00-वादनपर्यन्तं प्रवचनं करोमि। सम्यक्। प्रीति महोदय। सम्यक्, शोभनम्। ध्वनिः न आगच्छति। अहं श्रुतवान् यत् उक्तवती, सम्यक् एव आसीत्। शुभथिया महोदय। अहं 9:00-वादनतः 10:00-वादनपर्यन्तं विद्यालयं गच्छामि। अस्तु, शालिनी महोदय। हाँ महोदय, अहं 6:30-वादनतः 7:30-वादनपर्यन्तं पूजां वेदाध्ययनं च करोमि। सम्यक्, शोभनम्। अग्रे चलामः। तः पर्यन्तं, न कदा कः कदा कति वादनतः कति वादनपर्यन्तं किं करोति। अत्र प्रायशः सर्वेपि भवन्तः उक्तवन्तः, अतः पुनः आवश्यकता नास्ति। अहं मित्रेण सह नाटकं पश्यामि। तत्र सन्देशः तु सर्वेभ्यः उद्घटितः एव अस्ति, न ओन्ली फॉर एडमिन् तु नास्ति समूहे। अथवा कोऽपि अद्य सन्देशं कक्षायाः अनन्तरं कुर्यात् चेत् यदहं ह्यस्तनं सूत्रम् उक्तवान् आसं तत् सूत्रम् अहं समूहे प्रेषयिष्यामि, न? आं महोदय। यतोहि अन्यस्मिन् कार्ये व्यस्ताः भवम्, अनन्तरं विस्मृतवान्। इदानीं यदा मित्रम् आगतं मित्रेण, न तदा मम स्मरणे आगतम्। अस्तु। अहं मित्रेण सह नाटकं पश्यामि। एषा सीता सीतया, रमा रमया, गीता गीतया, न नदी नद्या। एषा सीतया सह मार्गे तिष्ठति। लता भगिनी भगिन्या, लता भगिन्या सह संवादं करोति। सः मित्रेण सह उद्याने अटति। माता रमया सह ओदनं पचति। ते
नायकः नायकेन ते नायकेन सह गृहम् आगच्छन्ति अनुजा शिक्षिकया सह गीतं गायति अनुजा शिक्षिकया सह गीतं गायति। तर्हि अत्र एवमेव दृष्ट्वा एकम् एकं वाक्यं वदन्तु अनन्तरं वयम् अग्रे चलिष्यामः। तर्हि गीता महोदय। आं महोदय। अहं जनन्या सह मन्दिरं गच्छामि। विजय दुबे जी। अहं मित्रेण सह मन्दिरं गच्छामि। हाँ, अन्यत्र कुत्रापि गच्छतु, सर्वे मन्दिरमेव गमिष्यन्ति। हाँ, शिक्षा नायक जी। विद्यालयं गच्छामि। हाँ, विद्यालयं गच्छतु। अहं भवता सह संस्कृतकक्षायां करोमि। संस्कृतकक्षायां करोमि एवं सम्यक्। भवता सह संस्कृतकक्षां गच्छामि न कक्षायां करोमि एवं सम्यक् नास्ति न कक्षां करोमि संस्कृतकक्षां करोमि न अथवा विद्यालयं गच्छामि विश्वविद्यालयं गच्छामि आपणं गच्छामि एवं वक्तुं शक्नोति। शिक्षा नायक जी। अहं भगिन्या सह विश्वविद्यालयं गच्छामि। सम्यक्। शालिनी महोदय। अहं मित्रेण सह ग्रन्थालयं गच्छामि। सम्यक्। शुभ अथिया महोदय। अहं मित्रेण सह विश्वविद्यालय गच्छामि। विश्वविद्यालयः विश्वविद्यालयं न। राधे राधे बालाजी। अहं सहोदर्या सह चलचित्रं पश्यामि। सम्यक्। धापू चौधरी। अहं शिक्षिकया सह पाठं पठामि। ऋषिराजः। अहं मित्रेण सह बनारसं गमिष्यामि। अस्तु। मित्रेण सह किमर्थं गच्छति? भगिन्या सह गच्छतु। राम सीतया सह। इदानीं तु भवतः मित्रमपि भवादृशः एव भविष्यति न लघु एव। अतः भगिन्या सह गच्छतु। प्रीति महोदय। अहं बालिका सह न बालिकया सह बालिकया रमा रमया छात्रा छात्रया शिक्षिका शिक्षिकया सीता सीतया न एवं प्रकारेण। अहं बालिकया सह उद्यानं गच्छामि। सम्यक् शोभनम्। अग्रे चलामः। विना योगे अपि तृतीया विभक्तिः भवति न कथम् इति पश्यामः। राष्ट्रभक्तेन विना देशः न शोभते। अध्यक्षः अध्यक्षेण पुत्रः पुत्रेण सेवाभावः सेवाभावेन सम्भाषणं सम्भाषणेन गृहिणी गृहिण्या न। तर्हि राष्ट्रभक्तेन विना देशः न शोभते पुत्रेण विना माता न शोभते। एवमेव भवन्तः अवगतवन्तः चेत् वाक्यानि वक्तुं शक्नुवन्ति। अत्र पश्यन्तु न। गीता महोदय। आं महोदय। शिक्षकेण विना कक्षा न शोभते। सम्यक्। कृष्णकान्त महोदय। अध्यापकेन विना जीवनं कठिनं भवति। अस्तु सम्यक्। शिक्षा नायक जी। जलेन विना जीवनं नास्ति। जलेन विना जीवनं नास्ति। हाँ। ऋषिराजः। अध्यापकेन विना पाठः न भवति। सम्यक् शोभनं। विजय दुबे। ईंधनेन विना वाहनं न चलति। धापू चौधरी। धनेन विना स्यूतः न शोभते। धन स्यूतः न शोभते न। राधे राधे बालाजी। अहं जनकेन विना
क्रीडाङ्गणं न गच्छामि। शोभनम। शुभ अथिया भाषा विना भाषा ज्ञानं नास्ति। भाष भाषा ज्ञानेन विना न अथवा भाषया विना भाषाभ्यासेन विना न भाषाभ्यासेन विना भाषा ज्ञानं न भवति। शालिनी महोदय। वायुवेन विना जीवनं नास्ति। अग्रे चलामः। विना न अभ्यासः प्रायः मन्ये अभवत् न भवन्तः एतस्य अभ्यासं कुर्वन्तु न अनन्तरं PDF अहं प्रेषयिष्यामि। हाँ अग्रे अस्ति श्वेताजी किञ्चित् बोधयिष्यति। वदतु। अत्र त्वा प्रत्ययस्य प्रयोगः किञ्चित् अहं पूर्वं बोधयामि अनन्तरं भवन्तः अभ्यासं कुर्वन्तु न। यदा सः विद्यालयं गत्वा पठति। यदा क्रियाद्वयं भवति किञ्चित् बोधयामि अनन्तरं पाठयतु भवतु। यदा क्रियाद्वयं भवति न किन्तु एका क्रिया एकं कार्यं कृत्वा तदनन्तरं द्वितीयं कार्यं भवति न। यथा सः गृहं गच्छति पाठं पठति तर्हि सः गृहं गत्वा पाठं पठति न। तर्हि नाम गृहं गतवान् अनन्तरं पाठं पठितवान्। तर्हि एकं कार्यं कृतवान् अनन्तरं द्वितीयं करोति अत्र क्रियाद्वयम् अस्ति। अतः अत्र भवति सः गृहं गत्वा पाठं पठति। तर्हि गच्छति गत्वा पतति पतित्वा एवमेव अग्रे चलतु। नमति नत्वा क्रीडति क्रीडित्वा। यथा सः मन्दिरतः नत्वा गृहम् आगच्छति। एकमेकं वदतु। पूर्वं वयम् अस्य अभ्यासं कुर्मः न। यथा क्रीडति किं भविष्यति वदन्तु। क्रीडित्वा पठति पठित्वा हसति हसित्वा लिखति लिखित्वा करोति कृत्वा खादति खादित्वा भवति पश्यति दृष्ट्वा अत्र दृष् धातुः अस्ति। अस्य रूपं चलति पश्यति पश्यतः पश्यन्ति किन्तु अत्र त्वा प्रत्यये भवति दृष्ट्वा न। अत्र पश्यत्वा न भवति न एवं किमपि न अत्र भवति दृष्ट्वा। पृच्छति दृष्ट्वा नयति नीत्वा स्मरति स्मृत्वा कृत्वा शृणोति श्रुत्वा चिन्तयति चिन्तयित्वा ददाति दत्वा क्रीणाति कृत्वा कृत्वा गायति गीत्वा गृह्णाति गृहीत्वा धावति धायित्वा स्पृशति स्पृष्ट्वा स्पृष्ट्वा भ्रमति भ्रमित्वा कृत्वा निन्दति निन्दित्वा चलति चलित्वा वदति चालयित्वा जानाति ज्ञात्वा त्यजति
त्यक्त्वा प्रेषयति प्रेषयित्वा इच्छति प्रेषयित्वा इष्ट्वा इष्ट्वा नयति नीत्वा नीत्वा रक्षति रक्षित्वा रक्षित्वा तरति ताडयति ताडयित्वा तरति तीर्त्वा किञ्चित् मध्ये मध्ये वयं वदामः न रोदिति रोदयित्वा रुदित्वा रुदित्वा हा धरति दर्शयति धरति रुत्वा धृत्वा रुत्वा न अनन्तरं बोधयति बोधयित्वा बोधयित्वा आवरणे अत्र प्रदत्तस्य क्रियापदस्य क्त्वान्तरूपेण रिक्तस्थानानि पूरयत् न अवधुना अत्र अस्ति भवन्तः वाक्यानि पूरयन्तु सुनीलः सदैव हसति वदति गीता महोदय सुनीलः सदैव हसित्वा वदति सम्यक् शिक्षा नायक पठित्वा गच्छन्ति हाँ अत्र किम् अस्ति एकवचने भवेत् द्विवचने भवेत् बहुवचने वा भवेत् किन्तु तथैव क्त्वा प्रत्यये तथैव रूपं चलति अव्ययवत् अस्ति न अतः छात्राः पठित्वा गच्छन्ति ऋषिराजः वन्दना लेखं लिखित्वा गृहं गच्छति अत्र भविष्यति लेखित्वा सम्यक् उक्तवती अत्र लिखित्वा न लेखित्वा अत्र दोषः अस्ति एक निमेष किमस्ति यत् मम पूर्वं यदासीत् अहं सम्यक् कृतवान् अस्मिन् यस्मिन् तत् पुनः विलुप्तं जातं तस्मात् अत्र समस्या भवति अत्र लिखति स्थाने लेखित्वा उत्तमम् किं भवति अत्र अग्रे चलामः वदन्तु महेन्द्र क्रीडित्वा गृहं गच्छति शिक्षा सः गणितं ज्ञात्वा छात्रान् पाठयति सम्यक् शिक्षा न गत्वा आपणं गत्वा लेखनीं क्रीणाति शिक्षा नायक जी आम् महोदय एषः आपणं गत्वा लेखनीं क्रीणाति कृष्णकांत महोदय राम वनं गत्वा रावणं हतति हतवान् अथवा हनति न अत्र नमति स्थाने नत्वा स्थाने धातुम् अत्र अस्ति न अतः अत्र भविष्यति नत्वा बालः देवं नत्वा आशीर्वादं प्राप्नोति शालिनी महोदय आं महोदय अहं क्षीरं पीत्वा निद्रां करोमि नवीनमपि वाक्यम् एवमेव वक्तुं शक्नुवन्ति वदन्तु नवीनमेव वाक्यम् अन्यः कः अहं वदतु महोदय
अहं अन्नं खादित्वा जलं पिबामि। सम्यक् शोभनं। अहं कटरा आपणं गत्वा पुस्तकं क्रीणामि। सम्यक्। अहं प्रातःकाले देवं दृष्ट्वा कार्यम् आरम्भं करोमि। कार्यारम्भं न अथवा कार्यस्य आरम्भं पृथक् करोति चेत् कार्यस्य आरम्भम् अथवा कार्यारम्भं करोमि। सम्यक्। गृहकार्यं कृत्वा अभ्यासं करोमि। चलतु। ऋषिराजः। अहं मन्दिरं गत्वा पूजां करोमि। अत्र अधुना वयं संख्यावाचनं कुर्मः न। तर्हि एकं वदन्तु। त्रीणि चत्वारि पञ्च षड् षट् द्वयमपि भवति। मूलरूपेण यत्र सन्धिः भवति यदा तदा षड् तथा च मूलं यदस्ति तत् षट् न। नव दश नव अष्ट सप्त षट् षट् पञ्च चत्वारि त्रीणि द्वे एकम् अधुना अग्रे द्वादश त्रयोदश चतुर्दश पञ्चदश षोडश सप्तदश अष्टादश नवदश विंशतिः। अब अधुना तथैव पृष्ठभागात् न अग्रे चलामः। एकविंशतिः द्वाविंशतिः समयं पठिष्यामः न। एक बारं केवलं पश्यन्तु अनन्तरम् अहं पृच्छामि न। यथा पञ्चवादनं सपाद अष्टवादनं सार्धचतुर्वादनं पादोन अष्टवादनं। कः समयः? कः समयः? कः समयः? सम्यक् ज्ञातवन्तः सर्वेपि। पुनः वक्तव्यस्य अत्र आवश्यकता मन्ये नास्ति न। अग्रे
सपाद पंचवादनम। पंचवादनम सपाद सपाद षट्वादनम सपाद षष्ठवादनम सपाद सप्तवादनम सपाद नववादनम सपाद एकादशवादनम सपाद दशवादनम ऋषिराजः कः समयः? सपाद द्वादशवादनम्। कृष्णकांत महोदय कः समयः? सपाद पंचवादन वादनम। सम्यक्। अग्रे प्रीति महोदय अत्र वदतु कः समयः? सपाद अष्टवादनम्। अत्र अधः यदस्ति 9:15 किं भविष्यति? सपाद नववादनम्। सपाद नववादनं। सम्यक्। तर्हि एवमेव अस्ति। अग्रे चलामः न। सार्धषड्वादनं कः समयः? सार्धषट्वादनम कः समयः? सार्धसप्तवादनम सार्ध अष्टवादनं कः समयः? सार्धअष्टवादनम अत्र तु नाम मध्ये भवेत्। तत्र सूची सम्यक् नास्ति। एषा सूची 7-8 मध्ये भवति चेत् सार्धसप्तवादनम्, 8-9 मध्ये भवति तदा सार्ध अष्टवादनं न साक्षात् सम्मुखे न भवेत् इति न भवतु नाम। चलतु अग्रे वदिष्यति शुभ अथिया महोदय कः समयः? सार्धषट्वादनम सप्तवादनम सार्धसप्तवादनम्। अस्तु। राधे राधे बालाजी महोदय। अस्तु सार्धपञ्चवादनम शालिनी महोदय। आं महोदय। हाँ अधुना कः समयः? अन्ते यदस्ति सार्ध एकादशवादनम सार्धदशवादनं। 10 अस्ति न, 11 कथं भविष्यति? सार्धदशवादनं भवतु। अग्रे चलामः। अत्र अस्ति पादोन पञ्चवादनं कः समयः? कः समयः? हाँ विजय जी महोदय कः समयः? पादोनषड्वादनम पादोनषड्वादनं। हाँ सम्यक्। शालिनी महोदय कः समयः? पादोन नववादनम अष्टवादनम। अष्टवादनम पादोन अष्टवादनं। शुभ अथिया महोदय कः समयः? पादोन सप्तवादनम पादोन सप्तवादनं। सम्यक्। धापू चौधरी कः समयः? पादोन नववादनम्। ऋषिराजः कः समयः? पादून एकादशवादनम्। सम्यक्। कः अवशिष्टः अस्ति इदानीं? कृष्णकांत महोदय। महोदय पादोन दशवादनम। शिक्षा नायक जी। पादून द्वादशवादनम्। चलतु सर्वेपि एतत् ज्ञातवन्तः। तर्हि इतोपि कस्यापि कोऽपि प्रश्नः तु नास्ति? इतोपि किमपि प्रष्टव्यं? यतोहि 5 निमेषाः अवशिष्टः अस्ति। तावत् वयं शान्तिमन्त्रम् उक्त्वा विरमाम, नाम शान्तिमन्त्रं वदामः। अनन्तरं यदि कस्यापि कोऽपि प्रश्नः अस्ति चेत् वार्ता भविष्यति न। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखमाप्नुयात्। ॐ शान्तिः शान्तिः शान्तिः। धन्यवादाः। पुनर्मिलामः। नमो नमः। राधे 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 राधे।